सर्वेभ्यः शुभ मध्याह्नं। स्वस्ति श्री शार्वर्वरि आश्वयुज बहुल चतुर्थ्याः सौम्यवासरस्य तदनुविंशत्युत्तरद्विसहस्रवर्षस्य वार्तासु भवतां सर्वेषां हार्दं स्वागतम्। सम्प्रति वार्ता शृण्वन्तां प्रवाचिका वैष्णवी कर्रा। अद्यतनवार्ताः। अमेरिकायां यः अमेरिकाध्यक्षस्य निर्वाचनमतदानकार्यक्रमः प्रारब्धः। प्रातः 6:00 यः न्यूजर्सी, न्यूयार्क, वर्जीनिया प्रदेशेषु च जनाः मतदानार्थं पङ्क्तिषु संस्थिताः आसन्। यः प्रातरभ्यन्तरे एव अर्ली वोटिंग प्रक्रियायां 90,09,00,000 स्वीयमतदानावकाशस्य सद्विनियोगम् अकुर्वन् इति। सद्यः अभिभूत टर्की भूकम्पे शताधिकाः जनाः दिवङ्गताः, किन्तु 4 वर्षीया एडा गेजिन् नाम्नी बालिका 4 दिनानि यावत् भवनसिद्धिनाम् अधोभागे मृत्युनाशयुद्धं कृत्वा यः सजीवरूपेण बहिरागता। अधुना तस्य आरोग्यं सामान्यरूपेण अस्ति इति समाचारः। नदीनां संरक्षणार्थं सर्वकारेण कोटिशः रूप्यकाणि व्ययक्रियमाणेषति। सर्वनद्यः एकवारमेव स्वच्छतामाप्तुं न शक्नुवन्ति, किन्तु गोदावरीनदीं प्रतिदिनम् एकसामान्यः चन्द्रकिशोर पाटिल महोदयः गत 5 वर्षेभ्यः प्रतिदिनं नासिक नगरस्य गोदावरीसेतोः समीपे स्थितेव प्लास्टिक् विविध आहारव्यर्थां च गोदावरीनद्यां क्षेपं निवारयन् अस्ति इति। सौंदर्य समस्यानां निराकरण 5,000 वर्ष पुरातन आयुर्वेद ग्रंथ आधारित सही आयुर्वेद लेवर आयुष। अम्बा किमपि सायं कर्वाणि। गोलु पिता एतस्य अन्तर्वस्त्रं परिवर्तयति वा? अन्यत् किमपि कार्यं नास्ति वा? एकस्य रक्षकः भवसि वा? एतं परितः एकोऽपि मशकः न सञ्चयेत्। गोलु तु इतोपि लघुबालकः, सः एकाकी कर्तुं न शक्नोति। एकाकी तु नास्ति, एकस्य गणे विद्यते गुड नाइट एक्टिव प्लस। यथा अल्पः मशकः भवन्ति तथा नार्मल मोड, यथा अधिकः भवन्ति तथा द्विगुणितशक्तियुक्तानि एक्टिव मोड। तन्नाम शिशूनां सम्पूर्णसुरक्षा साधिका। गोलु मशकः कोणात् निवारयतः? गोलु सामर्थ्यम् अल्पं न मन्यत। तर्हि नुदन्तु, सुखिनः भवन्तु। गत जुलै मासे 5 राफेल विमानानि भारतं प्रति समागतानि। अद्य इतोपि 3 राफेल विमानानि भारतं प्रति आगमिष्यन्ति इति केन्द्रसर्वकारः समासूचयत्। भारतः सर्वकारः 59,000 कोटि रूप्यकाणि व्ययं कृत्वा 36 राफेल विमानानां क्रयणेन फ्रान्स् देशात् सह सन्धिम् अकरोत् इति पूर्वसमाचारः। इतोपि अवस्थिता 28 राफेल विमानानि आगामि 21,200 वर्षान्ते आगमिष्यन्ति इति। यः प्रमुखः विद्युत् वाहनं निर्माणसंस्था ETO मोटर्स् कर्मागारः भाग्यनगरे 1,00,000 कोटि रूप्यकाणि कर्मागारकस्य निर्माणः तेलङ्गाना सर्वकारेण सह सन्धिम् अकरोत्। आगामि केवलं 5 वर्षेषु एव निर्माणं समाप्य त्रिचक्रवाहनानि लिथियम् अयान् विद्युत् कोशेषु निर्मास्यामः इति वार्ताः। धन्यवादः।